अग्रजे नगरे मम अधिकांश मित्रेषु ईमेल इति विद्युत आण्विक पत्र संकेताः सन्ति। अहमपि ईमेल संकेतं रचयितुम् इच्छामि। अपि अहमपि एकं ईमेल संकेतं उद्घाटयितुं शक्नोमि। नूनमेव रोहन, त्वमपि विविध सेवानां माध्यमैः निज विद्युत आण्विक संकेतं उद्घाटयितुं प्रभवसि। परं कथम् अग्रजे, अहं तु ईमेल विषये न किमपि बोद्धि। अस्तु, अहं त्वां दर्शयिष्यामि यत् वैद्युत आण्विक संकेत सेवा द्वारा त्वं निज संकेतं कथं रचयिष्यसि। शोभनम् अग्रजे, वैद्युत आण्विक पत्र संकेतः ईमेल इति अन्तर्जाल सेवायां संदेशानां विनिमयस्य एको विधि वर्तते। वैद्युत आण्विक संकेते भूरि प्रभागाः भवन्ति, प्राप्तकर्ता क्षेत्रं, विषयभागः, संदेशभागश्च। एतेषाम् अनुभागानाम् उपयोगाय भवतः पार्श्वे एकेन वैद्युत आण्विक पत्र संकेतेन भाव्यम् वेब इति तरङ्गाधृतः भूरिशः वैद्युत आण्विक पत्र संकेत सेवाः उपलब्धाः सन्ति, यथा जीमेल, याहू, हॉटमेल चेति। भवान् एतेषु कस्मिंश्चिदपि निज वैद्युत आण्विक पत्र संकेतं रचयितुं प्रभवति। जीमेल संकेतं रचयितुं क्रमः: प्रप्रथमं वेब ब्राउजर इति तरंग संचालक संकेतः उद्घाटनीयः। ततश्च संकेत विषये www.com इति टङ्कनीयम्। तदनु गो इति नामके पिञ्जे नोदनीयम्। तत्पश्चात् नूतन संकेतः रचनीयः इत्यत्र नोदनीयम्। सम्प्रति अन्तर्जालारोहण पुरस्सरं पञ्जीकरणावेदनं पूरणीयम्। पुनः अग्रे इति पिञ्जः नोदनीयः। तदनु जीमेल इत्यत्र निरन्तरतापिञ्जे नोदनीयम्। साम्प्रतं भवान् निज वैद्युत आण्विक पत्र संकेतं प्रयोक्तुम् अर्हति। जीमेल संकेतं यावत् प्राप्तुं भवता पूर्वं साइन इन इति विधेयम्। एतदर्थं पूर्वं जीमेल गृहपृष्ठे गत्वा संगणक मुखपृष्ठे दक्षपक्षे प्रदर्शिते स्वकीये उपयोगकर्तुः नाम, कूटगुप्त संख्या, शब्दाश्च अंकनीयाः। ततश्च साइन इन इति पिञ्जः प्रणोदनीयः। अधुना भवान् स्वकीयं संकेतपृष्ठं द्रष्टुम् अर्हति। पृष्ठे विभिन्न उपप्रभागाः इनबॉक्स, स्टार्ट इम्पोर्टेंट, सेंट मेल, ड्राफ्ट कंपोज चेत्यादयः भवन्ति। एतेषु उपप्रभागेषु तत्तत् सम्बद्ध विषयाः संधारिताः भवन्ति। इनबॉक्स इत्यत्र प्राप्य सन्देशाः सुरक्षिताः जायन्ते। इनबॉक्स इति अन्तर्पेटिका विकल्पे प्रणोद्य भवान् आगत सन्देशान् द्रष्टुं पारयति। भवान् निज अन्तर्जालारूढैः मित्रैः साकमपि सम्भाषणमपि कर्तुं शक्नोति। दक्षिणभागे भवान् प्राप्त ईमेल पत्राणि द्रष्टुम् अर्हति, अथ च तानि पत्राणि उद्घाटयितुमपि प्रभवति। यदि भवान् ईमेल पत्र प्रेषकाय प्रत्युत्तरितुम् इच्छति तर्हि दक्षिणभागे दृश्यमानं शूलसंकेतं नुदतु। ततश्च रिप्लाई इति प्रत्युत्तरपिञ्जे नोदनं करोतु। तत्र एका रिप्लाई बॉक्स इति प्रत्युत्तरपेटिका द्रक्ष्यते, यत्र सेवायाम् इति भागे प्राप्तकर्तुः वैद्युत आण्विक पत्र संकेतः लेखिष्यते। सन्देशभागे स्वकीयं प्रत्युत्तरं टङ्कनीयम्। पुनश्च पत्र प्रेषणाय उपरि दक्षिणपार्श्वे दृश्यमानं प्रेषय इति पिञ्जं नुदन्तु। अग्रजे, कस्मै अपि एकस्मै मित्राय वैद्युत आण्विक पत्रं कथं प्रेषयितुं शक्नोमि? इदं तु अतिशयं सरलं वर्तते। केवलं अधोदत्त पदानाम् अनुसरणं करोतु। कम्पोज इत्यत्र नोदनीयम्। तत्र एकं नूतनं विंडो इति विलोकयिष्यते। ततश्च सेवायाम् इत्यत्र प्राप्तकर्तुः संकेतः टङ्कनीयः, यस्मै भवान् सन्देशं प्रेषयितुम् ईहते। कतिपयजनेभ्यः युगपदेव सन्देशं सम्प्रेषयितुम् सेवायाम् इत्यत्र अल्पविरामपूर्वकं तेषां संकेतान् उटङ्क्य सर्वेभ्यः सहैव सन्देशं प्रेषयितुम् प्रभवति।
अतः परं विषयः इत्यत्र स्वसन्देशविषयं लिखतु। ततश्च ततः अधोभागे सन्देशक्षेत्रे सन्देशं लिखतु। विषयक्षेत्रस्य साक्षात् अधोभागे अटैच फाइल इत्यस्मिन् नुदित्वा निजसन्देशेन सार्धं विवरणजातं चित्राणि चापि प्रेषयितुं शक्यन्ते। सन्देशक्षेत्रस्य साक्षात् उपरितने फॉर्मेटिंग इति प्रारूपं पिञ्जे भवान् स्वेच्छानुरूपं सन्देशं प्रारूपयितुं शक्नोति। पुनः स्वसन्देशं प्रेषयितुं प्रेषय इति पिञ्जं नुदतु। साफल्येन प्रेषितानि सर्वाण्यपि ईमेल पत्राणि फोल्डर इत्यत्र सुरक्षितानि भविष्यन्ति। भवतः केचन अपूर्णाः सन्देशाः ड्राफ्ट फोल्डर इत्यत्र सुरक्षिताः भविष्यन्ति। भवान् एतान् ड्राफ्ट स्थान सन्देशान् कदाचिदपि सम्पूर्य प्रेषयितुं पारयिष्यति। नवीन सन्देशं लेखितुं प्रप्रथमं कम्पोज इति नूतन सन्देशश्चय इत्यत्र नोदनीयम्। ततः परं टु इति प्रापकभागे प्रापकस्य ईमेल सङ्केतः अपि टङ्कनीयः, यस्मै भवता पत्रमेतत् प्रेषणीयमस्ति। यदि भवान् सन्देशस्य प्रतिकृतिम् अन्यस्मै अपि प्रेषयितुम् इच्छति चेत् तस्यापि ईमेल सङ्केतः सीसी इति पेटिकायां लेखनीयः। सीसी इत्यस्य अर्थः कार्बन् प्रतिलिपिः वर्तते। पुनश्च सम्प्रति विषयप्रभागे सन्देशस्य संक्षेपविषयं टङ्कयतु। अधुना विषयभागस्य साक्षात् अधोभागे रिक्तस्थाने स्वसन्देशं लेखितुं शक्नोति। अग्रजे, एतत् सर्वं बोधनाय भवत्यै धन्यवादाः। ईमेल पत्राणां प्रत्युत्तरस्य विधयः सन्ति। आदौ सन्देशः चेतव्यः, ततश्च रिप्लाई इति प्रत्युत्तरपिञ्जे नोदनीयम्। तदा भवान् कम्पोज इति निर्माणपृष्ठे निर्दिष्टो भविष्यति, यस्मिन् प्रेषकस्य ईमेल सङ्केतः सन्देशविषयश्च पूर्वतः एव पञ्जीकृतौ स्याताम्। सम्प्रति विषयभागस्य अधस्तात् रिक्तस्थाने स्वसन्देशं लिखतु। यदि भवान् सन्देशं ड्राफ्ट सन्देशमेव सुरक्षितम् इच्छति चेत् सेव् ड्राफ्ट् उत वा सेव् नौ इत्यत्र नुदतु। स्वसन्देशं प्रेषयितुं प्रेषय इति पिञ्जं नुदतु। भवान् वैद्युत् आण्विकपत्रेण साकं विवरणानि चित्राणि चापि संयोजयितुम् अर्हति। कम्पोज पृष्ठे सर्वतोऽधोभागे अटैच फाइल इत्यत्र नुदतु। तदा एकं नूतन विंडो फलकं तत्र प्रकटयिष्यति। तत्र भवता यत्र विवरणजातानि सन्ति तत् चयनीयम्। यां विवरणपञ्जिकां योजयितुम् इच्छति ताम् अन्विष्य तन्नोदनीयम्। तत्पश्चात् विंडो फलके ओपेन् इत्यत्र नुदतु। या पञ्जिका संयोजिता सा विषयपेटिकायाः अधस्तात् दृष्टौ आयास्यति। तदा सन्देशप्रेषणाय प्रेषय इति पिञ्जे नोदनीयम्। सन्देशान् अपाकर्तुं सर्वादौ अन्तः पेटिकां नुदतु। तदनु तेषां पार्श्वे निर्मित चेक् इत्यत्र नुदतु। ततः परं पृष्ठोपरि डिलीट् इत्यत्र नोदनीयम्। आदौ साइन् आउट् इति गवेषणीयम्, यच्च प्रायशः वैद्युत् आण्विकपत्रसङ्केतस्य उपरिष्टात् दक्षिणपार्श्वे भवति। ततः बहिर्गन्तुं साइन् आउट् इत्यत्र नोदनीयम्। येन भवता ईमेल पत्रं प्राप्तं तस्मै प्रत्युत्तरितुं रिप्लाई इति विकल्पः चयनीयः। प्राप्तसन्देशेभ्यः सर्वेभ्यः प्रत्युत्तरणाय रिप्लाई आन् इति नुदतु। यदि भवान् कमपि विशेषसन्देशं कस्मैचिदपि एतादृशाय जनाय प्रेषयितुम् इच्छति यस्य सङ्केतः कस्मिन्नपि भागे नास्ति, एतदर्थं भवान् फॉर्वर्ड् पिञ्जं नुदतु। अधुना भवान् निजसङ्केतं प्रविश्य दर्शयतु, एकं सन्देशं रचयतु तथा चित्रसहितं मित्राय सम्प्रेष्य दर्शयतु। आम्, अहमपि स्वयमेव कर्तुम् उत्साहितोऽस्मि। प्रथमः चरणः जीमेल गृहपृष्ठे स्वकीय ईमेल आईडी गुप्तसङ्ख्या च नोदयतु। द्वितीयः चरणः कम्पोज बटन् इत्यत्र नुदतु। तृतीयः चरणः
टु इत्यत्र मित्राणि इति टङ्कय। चतुर्थः चरणः सब्जेक्ट् इत्यत्र स्वसन्देशः लिखतु। पञ्चमः चरणः अटैच् फैल् सह छायाचित्रम् अपि संलग्नं कुरु। षष्ठः चरणः नूतनं पटलं समागमिष्यति ओपेन् इत्यत्र नुदतु। सप्तमः चरणः सन्देशस्थले सन्देशः लिखतु। अष्टमः चरणः सेण्ड् बटन् इति नुदतु। अन्तर्जालप्रयोगस्य नैके रोचकाः विधयः सन्ति। तेषु एकस्तु भवान् वाय्स् मेल् इति शाब्दिकसन्देशं प्रेषयितुं शक्नोति अथवा अन्तर्जालस्य प्रयोगं सचलदूरभाषमिव कर्तुं प्रभवति। सत्यम् अग्रजे, इदं तु अत्यन्तं रोमाञ्चकरं वर्तते। सत्यं रोहन, बहव्यः एतादृश्यः सेवाः सन्ति याश्च अन्तर्जालमपि दूरभाषीय सौविध्यान्वितं कुर्वन्ति। भवती तासु कासाञ्चिद् विषये कृपया मां बोधयतु। नूनमेव साम्प्रतं वयम् एतादृशीनां सेवानां विषये चर्चां कुर्मः। वाय्स् ओवर् इण्टर्नेट् प्रोटोकाल् एकः प्रविधिः अस्ति यस्य उपयोगः अन्तर्जाले दूरभाषीयसेवाभ्यः क्रियते। VOIP द्वारा अन्तर्जाले VOIP सेवा प्रदातुः मानकसङ्गणकीयशाब्दिकप्रणाल्याः प्रयोगेण दूरभाषं कर्तुं शक्यते। VOIP इति तन्त्रं लम्बायमानसुदीर्घसुदूरस्थपारम्परिकदूरभाषस्य अपेक्षया अल्पमूल्येषु एव दूरभाषसेवां प्रददाति। VOIP तन्त्रस्य प्रमुखोदाहरणमस्ति स्काइप्। चलतु जानीमः स्काइप् इत्यस्य आनयनं प्रयोगः च कथं भवति। स्काइप् सञ्चालनस्य एकम् उपकरणमस्ति यच्च अन्तर्जालमाध्यमेन आविश्वं कुत्रचिदपि निःशुल्कमेव सम्भाषणस्य अनुमतिं प्रयच्छति। भवान् निजसङ्गणकद्वारा स्काइप् प्रयोगकर्त्रा साकं तारीयदूरभाषप्रयोक्त्रा सह उताहो जङ्गमदूरभाषधारकेण सममपि निःशुल्कमेव दूरभाषयितुं शक्नोति। स्काइप् द्वारा त्वरितसन्देशप्रेषणं शाब्दिकसन्देशप्रेषणं दृश्याङ्कनसन्देशप्रेषणं चेति सौविध्यवैशिष्ट्यं प्राप्तुं शक्यते। साम्प्रतं पृष्ठं निष्कासनार्थं विषये जानीमः। प्रप्रथमं स्टार्ट् पिञ्जे नुदतु, ततश्च अन्तर्जाल एक्स्प्लोरर् इत्यत्र नुदतु। यदा एकवारं अन्तर्जालम् उद्घाट्यते तदा सङ्केतक्षेत्रे www.skype.com इति टङ्कयतु। अधुना गो इति पिञ्जं नुदतु। सम्प्रति स्काइप् तन्त्रस्य गृहपृष्ठम् उद्घाटितं भविष्यति। ततः डाउनलोड इत्यत्र नोदनं करोतु। डिवाइस इति यन्त्रक्षेत्रे सङ्गणकं डिफाल्ट रूपेण प्रचितम् अस्ति। तत्पश्चात् गेट् स्काइप् फॉर विंडोज डेस्कटॉप डेस्कटॉप पिञ्जः प्रणोदनीयः। सम्प्रति स्काइप सेटअप डॉट एक्स इत्यत्र प्रारम्भिकं पृष्ठं दृष्टिपथम् आयास्यति। तदनु एतत् सङ्गणके समुचितस्थले सुरक्षितं सेव् इति पिञ्जः नोदनीयः। एतत् उपकरणं स्थापयितुं तत्र गच्छन्तु यत्र सेटअप पञ्जिका सुरक्षितास्ति। ततश्च स्काइप इत्यत्र पञ्जिकायां वारद्वयं नुदतु। पञ्जिकाम् उद्घाटयेत्। सुरक्षा सञ्चेतना दृग्गोचरी भविष्यति। साम्प्रतं स्थापनायाः प्रक्रियां प्रवर्तयितुं इन् इति पिञ्जं नुदतु। अधुना ड्रॉप डाउन सूचीतः आङ्ग्लभाषां चिनोतु, ततश्च जी एग्री नेक्स्ट इति पिञ्जं नुदतु। तदा स्काइप तन्त्रस्य स्थापना समारप्स्यते। यावत् स्थापनप्रक्रिया न सम्पद्यते तावत् प्रतीक्षणीयम्। यदा स्थापना सम्पन्ना जायते तदा नूतनसङ्केतं रचयितुं क्रियेट अकाउंट इति पिञ्जः नोदनीयः। तदा एकं साइन इन इति वेबपृष्ठं प्रकटी भविष्यति। सम्प्रति पञ्जीकरण आवेदनपत्रे आवश्यकं विवरणजातं प्रपूर्यताम्। अधुना सुरक्षा गोपशब्दं लिखतु, ततश्च जी एग्री इति पिञ्जं।
सम्प्रति अहं भवन्तं शिक्षयामि यत् सम्पर्कितैः जनैः साकं सम्भाषणावसरे स्काइप तन्त्रस्य प्रयोगः कथं करणीयः। आम्, कृपया शीघ्रं शिक्षयतु। एतत् सर्वं तु महत् रुचिकरं प्रतिभाति। स्काइप तन्त्रं सञ्चालयितुं निज स्काइप नाम गुप्त सुरक्षा शब्दांश्च लिखतु, ततः साइन इन पिञ्जं नुदतु। सम्प्रति यदि भवान् स्काइप तन्त्रे सम्पर्कं योजयितुम् इच्छति, सम्पर्क सूच्यां नुदतु। संयोज्य इति विकल्पं चिनोतु, पुनः सर्च स्काइप डायरेक्टरी इति नुदतु। येन जनेन भवान् सम्पर्कयितुम् इच्छति तस्य ईमेल संकेतः दूरभाषसंख्या नाम स्काइप नाम वा लिखतु। सम्पर्कम् अन्विष्य एड कॉन्टैक्ट पिञ्जं नुदतु। एका सम्पर्क प्रार्थना पेटिका उद्घाटयिष्यते, येन भवान् सम्पर्कयितुम् ईहते। तं जनम् आमन्त्रयितुं सेंड रिक्वेस्ट इति पिञ्जं प्रणुदतु। यदा अनेन जनेन आमन्त्रणं स्वीकरिष्यते, तदा सः जनः भवतः सम्पर्कसूच्यां प्रदर्शितो भविष्यति। भवान् सम्पर्कसूचीतः अन्तर्जालारूढस्य जनस्य नाम चित्वा सम्भाषणं साधितुं शक्नोति। सम्पर्कसूच्यां यो जनः अन्तर्जालारूढो भवति, तस्य नाम्नः पार्श्वे हरितचिह्नं भवति। यदि भवान् केनापि साकं सम्भाषितुम् इच्छति चेत् कॉन्टैक्ट्स पिञ्जस्य नोदनं करोतु। तस्य सम्पर्कितस्य नाम्ना सार्धं एका सम्भाषणपेटिका उद्घटिष्यते। निज कर्सर इति दिग्दर्शकचिह्नं सम्भाषणपेटिकायां नयतु। सन्देशं च टङ्कयतु। सन्देशं प्रेषयितुं सेंड इति पिञ्जे नोदनं कृत्वा एंटर पिञ्जं नुदतु। वाचिकसम्भाषणाय कॉल इति पिञ्जं नुदतु। यदि सम्पर्कितजनेन दूरभाषः उत्थाप्यते चेत् भवान् तेन सह सम्भाषितुं प्रभवति। दूरभाषविच्छेदनाय एंड कॉल इति पिञ्जः प्रणोदनीयः। यदि भवतः सङ्गणके वेब छायाङ्कनयन्त्रमपि स्थापितमस्ति चेत् भवान् दृश्यश्रव्यसम्भाषणमपि कर्तुं शक्नोति। दृश्यश्रव्यदूरभाषाय वीडियो कॉल इति विकल्पं चिनोतु। भवान् सम्पर्कितेन जनेन सह पञ्जिकाश्चापि विनिमयितुं शक्नोति। पञ्जिकाः विनिमयितुं पूर्वं कन्वर्सेशन इति पिञ्जं चिनोतु, पुनः सेंड पिञ्जं चिनोतु, ततश्च फाइल विकल्पं चिनोतु। भवान् यां पञ्जिकां प्रेषयितुम् इच्छति ताम् अन्विष्य पुनः ओपन इति विकल्पे नुदतु। भवता सम्पर्कितः जनश्चापि भवते पञ्जिकाः प्रेषयितुं पारयति। यदि केनापि कापि पञ्जिका प्रेषिता अस्ति चेत् सम्पर्कसूच्याः सूचनाफलके अग्निवर्णात्मकं चिह्नं भविष्यति। भवान् सेव् एज पिञ्जं चित्वा पञ्जिकाः प्राप्तुम् अर्हति। तत् स्थानं चिनोतु यत्र पञ्जिकाः सुरक्षितम् ईहते, ततश्च सेव् पिञ्जं नुदतु। पञ्जिकाः उद्घाटयितुम् ओपन फाइल उत वा शो इन फोल्डर इत्यत्र नुदतु। समाप्य च साइन आउट कर्तुं प्रथमं स्काइप इत्यस्मिन् नुदित्वा साइन आउट इति विकल्पं चिनोतु। सम्प्रति अहं भवन्तं स्काइप प्रयुञ्जानं दृष्टुमिच्छामि। प्रथमः चरणः स्काइप इति प्रारभतु। द्वितीयः चरणः स्काइप नाम पासवर्ड इति टङ्कयित्वा साइन इन इति लिखतु। तृतीयः चरणः सम्पर्क पिञ्जः नुदतु। चतुर्थः चरणः कॉल वीडियो इति पिञ्जः नुदतु। अहं भवन्तम् एका अपर सेवायाः विषये सूचयामि, यस्याः प्रयोगोऽपि तदेव उद्देश्यार्थं भवति। एतच्च हेङ्ग् औट् इति कथ्यते। हेङ्ग् औट्? आम्, हेङ्ग् औट्। एतद्धि गूगल समवायेन विकसितम् एकं त्वरितसन्देशवाहकं दृश्यश्रव्यसम्भाषणमञ्चः वर्तते। एतद्धि गूगल समवायस्य उत्पाद टॉक, गूगल प्लस, मैसेंजर, हैंगआउट चेति सन्देशवाहक त्रयस्य मिश्रित संस्करणं वर्तते। हैंगआउट द्वारा द्वैधिकाः जनाः सम्भाषितुं प्रभवन्ति। हैंगआउट तन्त्रे भूरिशः वैशिष्ट्यानि सन्ति।
हैंग आउट इत्यस्य प्रयोगार्थम् अधो लिखित क्रमम् अनुसरतु। प्रथमं गूगल प्लस इत्यत्र हैंग आउट चिह्नं सृजतु। गूगल प्लस एकं सामाजिक संचार संजालम् अस्ति यच्च गूगल संकेत धारकेभ्यः विनिर्मितमस्ति। सम्प्रति हैंग आउटस्य फ्रेम इति गवेषयामः। हैंग आउट गूगल प्लस पृष्ठे दक्षिण हस्तं प्रति स्थितं भवति। अग्रे एकं नूतनं हैंग आउट निर्मातुं हैंग आउट सूच्यां सर्वोपरि न्यू हैंग आउट इत्यत्र नुदतु। इयं सूची भवतः सम्पर्कितानां सूच्यां गूगल प्लस इत्यस्य च चिह्ने परिवर्तिता भवति। यं जनं भवान् हैंग आउट तन्त्रेण योजयितुम् इच्छति तस्य नाम्नः पूर्ववर्तीपेटिकां निरीक्ष्यताम्। जनानां मण्डलीनां च गवेषणा भवान् सर्च बॉक्स इत्यत्र नाम्ना ईमेल संकेतेन दूरभाष संख्यया चापि कर्तुं शक्नोति। अधुना गूगल प्लस हैंग आउट इत्यत्र सम्भाषणं कर्तुं तत् जनेषु चिनोतु यैः समं भवान् संलापितुम् इच्छति। एकं लघु विंडो फलकं प्रकटयिष्यति। बक्से लेखं लिखेत् ततः एंटर विकल्पं नुदतु। यदि भवान् निज सम्भाषणे इमोजी योजयितुम् ईहते तर्हि स्मयमानेषु मुखचित्रेषु नोदनं करोतु अथवा दक्षिणपक्षतः मन्दहासान्वितानि मुखचित्राणि संयोजयतु। मनोभावानाम् इमोजी इत्यस्य च एका सूची प्रकटयिष्यति। भवान् ताम् प्रयोक्तुम् शक्नोति। इमे कतिपयवर्गेषु विभाजिताः भवन्ति यच्च मनोभावानुसारि प्रचेतुम् शक्यन्ते। भवान् सम्भाषणपेटिकायाः वामतः छायाङ्कनचिह्नम् प्रचीय चित्राणि अपि योजयितुम् प्रभवति। अनेन चिह्नेन सङ्गणकतः चित्राणां चयनार्थं विकल्पाः दर्शयिष्यन्ति अथवा मोबाइल यन्त्रेषु विकल्पसूची प्रकाशयिष्यति। भवान् चित्राणि स्वीकर्तुं निज वेब छायाङ्कनयन्त्रस्य अथवा दूरभाषीयविकल्पस्य च प्रयोगं कर्तुं पारयति। उताहो भवान् अन्येभ्यः श्रोतोभ्यश्चापि चित्राणि योजयितुं शक्नोति यथा सङ्गणकेन दूरभाषीयमेमोरीति स्मारणपत्रेण च। सम्भाषणं दृश्य श्रव्य सम्भाषणे परिवर्तितुं सम्भाषणपेटिकायाः उपरिष्टात् स्थितं दृश्याङ्कनं पिञ्जं नुदतु। अपरस्मै जनाय सूचना सम्प्राप्ता भविष्यति यत् भवान् दृश्य श्रव्य सम्भाषणाय प्रयतते। भवान् सङ्गणक दूरभाषाभ्याम् द्वाभ्यामपि दृश्य श्रव्य सम्भाषणं कर्तुं शक्नोति। यदि भवान् निज सम्भाषणव्यवस्थां समन्वेतुमिच्छति तर्हि विंडो फलके गियर आइकन इत्यत्र नुदतु। अनेन अचीव सेटिंग्स चयनेन भवान् सम्भाषणम् अवरोद्धुमपि पारयति। आत्मना साकं सम्भाषणं वारयितुं शक्नोति। भवान् दूरभाषप्रयोगं कुर्वन् अस्ति चेत् मेन्यू इति सूचीपिञ्जं चिनोतु ततः तत्रागतं विकल्पं नुदतु। भवान् सम्भाषणफलकस्य वामतः ग्रो अप हैंग आउट पिञ्जं प्रणोद्य सामूहिकसम्भाषणमपि कर्तुं प्रभवति। चेक बॉक्स इत्यत्र नुदित्वा भवान् समूहनिर्माणमपि कर्तुं शक्नोति यत्र भवान् सामूहिकसम्भाषणं कर्तुम् ईहते। भवान् सम्भाषणमिदं भविष्यकालेऽपि द्रष्टुं यूट्यूब मध्ये संरक्षितुं शक्नोति। किमिदं रोमाञ्चकं नासीत्? सम्प्रति वयं गतिविधौ सहभागं भजामः। रोहन अद्यत्वे विश्वस्मिन्नपि विश्वे जनाः अन्यैः साकं सम्भाषितुं फेसबुक इति मुखपुस्तकस्य उताहो अन्येषां सामाजिकसञ्चारमाध्यमानां प्रयोगं कुर्वन्ति। अग्रजे फेसबुक सामाजिकसञ्चारमाध्यमानि च कानि सन्ति? अहं बोद्धुं न प्रभवामि। ओहो चिन्ता मास्तु, अहं तेषां विषयेऽपि तुभ्यं सूचयामि। सामाजिकसञ्चारसाधनं तत् माध्यमं दर्शयति यत्र जनाः अन्तर्जालसञ्चारद्वारा परस्परसम्बद्धजनैः साकं सम्भाषणं कुर्वन्ति, सूचनां च प्रेषयन्ति।
सामाजिक संचार साधनम् अन्तर्जालीय सञ्चाराणां संग्रहो वर्तते, यत्र च सामूहिक निवेशः परस्परं सम्भाषणं विषयाणां वितरणं सहयोगाचरणं च एकत्रीकृतानि सन्ति। सामाजिक संचार साधनानां तन्त्राणां उदाहरणानि सन्ति फेसबुक, ब्लॉग, ट्विटर, लिंक इन चेति। सामाजिक संचार साधनानां बहु प्रकाराः सन्ति, चलतु वयं तेषां विषयेपि जानीमः। सामाजिक संचार साधनानां उपकरणानि सन्ति अन्तर्जालारूढ सम्भाषणं, ब्लॉग, सामाजिक सञ्जालम्। अन्तर्जाले कीदृशानामपि विचाराणां विनिमयः अन्तर्जालीयं सम्भाषणं कथ्यते, यत्र लिखितसन्देशसञ्चारप्रेषकाः प्रापकाश्च तत्काल एव सम्बद्धाः भवन्ति। अन्तर्जालीय सम्भाषणं बिन्दुतः बिन्दुपर्यन्तं सञ्चारेण समं बहुप्रसारणीय सञ्चारत्वेनापि अभिधातुं शक्नुमः, यत्र बहवो जनाश्च एकस्य जनस्य सन्देशान् एकस्मिन्नेव क्षणे प्राप्तुम् अर्हन्ति, अनेन सह वाचिकं लिखितं वा सम्भाषितुं शक्नुवन्ति। याहू मेसेंजर, जी टॉक चेति अन्योदाहरणे वर्तेते। ब्लॉग तु व्यक्तिविशेषस्य समूहस्य सङ्घटनस्य वा स्थापितं विवरणजातं भवति। ब्लॉग इत्यस्य प्रयोगः अन्तर्जाले लिखित्वा विचाराणां विनिमयीकरणे क्रियते। सद्यः घटितघटनानां सूचनार्थं वादविवादविषयस्य उपस्थापनार्थञ्च प्रयुज्यते। ब्लॉग इत्यस्य उदाहरणे स्तः ब्लॉगर वर्ड प्रेस चेति। सामाजिकसञ्जालमेकः मञ्चः अस्ति यच परस्परसम्बद्धजनेषु सामाजिकसम्बद्धं रचयति, ये मिथः आकर्षिताः रुचिमन्तश्च वर्तन्ते। फेसबुक, ट्विटर, लिंक इन। साम्प्रतिके समये फेसबुक सर्वातिशयप्रसिद्धसामाजिकसञ्चारेषु अन्यतमं वर्तते। अहं भवते दर्शयामि यदस्य प्रयोगः कथं क्रियते। नूनम् अग्रजे अहं फेसबुक सञ्चालनाय उत्सुको वर्ते। सर्वादौ फेसबुक प्रयोगस्य पद्धतिः। प्रथमं वेब ब्राउजर फलकम् उद्घाटयतु। तदा सङ्केतस्थले www.facebook.com इति टङ्कयतु। ततश्च गो इति पिञ्जं नुदतु, उत वा एंटर पिञ्जं चिनोतु। साइन अप इत्यत्र पेटिकायाम् आवश्यकविवरणं प्रपूरयतु, ततश्च साइन अप पिञ्जं नुदतु। तत्र भवान् चरणत्रयात्मकं पञ्जीकरणप्रक्रियायां प्रापयिष्यति। अधुना सम्पर्के जनान् योजयितुं फाइंड फ्रेंड्स इति विकल्पे नुदतु। भवान् एतत् त्यक्तुमपि शक्नोति। पुनः प्रोफाइल इत्यस्य विवरणं प्रपूरयतु। भवान् एतत् कार्यं त्यक्तुमपि शक्नोति। भवान् सङ्गणके स्थितं निजचित्रं तत्र संश्लेष्टुमपि शक्नोति। तदनु सेव् एण्ड् कण्टिन्यू इति पिञ्जं नुदतु। भवतः फेसबुक सङ्केतः विरचयिष्यते। भवान् फाइंड पीपल यू नो इत्यत्र गत्वा जनानां नामानि ईमेल सङ्केतं वा लिखित्वा तान् अन्वेष्टुं योजयितुं च शक्नोति। भवान् नैजीम दशामपि फेसबुक मध्ये प्रदर्शयितुं पारयति। एतदर्थं स्टेटस इति पिञ्जस्य नोदनं करोतु, ततश्च निजदशां विवृणोतु, पोस्ट विकल्पं प्रणोद्य प्रेषयतु च। टाइमलाइन टैब इत्यत्र भवान् कार्यस्थानस्य, नगरस्य, विद्यालयस्य, तत् सम्बद्ध विषयाणां च विवरणं प्रदातुम् अर्हति। टाइमलाइन बार इत्यत्र एकं सर्च बॉक्स इति अन्वेषणमञ्जूषापि भवति, यत्र भवान् मित्राणां नामोल्लेखेन तान् अन्वेष्टुमपि शक्नोति, तेषां प्रोफाइल दृष्टुमपि शक्नोति। मित्रतायाः निवेदनं प्रेषयितुं एड फ्रेंड इत्यत्र नुदतु। एकवारं यदा भवान् फेसबुक कार्यं समापितवान् तदा सेटिंग चिह्ने नोदनं कृत्वा साइन आउट विकल्पं चित्वा लॉग आउट विकल्पं नुदतु। अधुना भवान् फेसबुक सङ्केतधारकोऽस्ति। यदा भवता पुनः दर्शनीयं भवति तदा सङ्केतलेखनपूर्वकं पुनः सुरक्षाशब्दं विलिख्य साइन इन करोतु।
फेसबुक संकेतः भवते संदेश संप्रेषणाय अनुमतिं ददाति यत् भवतः मित्रैः संपर्कित जनैः वा पठितुं शक्यते। संदेशं प्रेषयितुं स्टेटस मेसेज इत्यत्र अधस्तात् ब्लैंक बॉक्स इत्यत्र नुदित्वा निज संदेशं टङ्कयतु, ततः पोस्ट इति विकल्पं चित्वा प्रेषयतु। कस्मिंचिदपि चित्रे संदेशेषु वा स्वविचारान् प्रस्तोतुं तस्य अधोभागे कमेंट इत्यस्मिन् नुदतु। तत्र एकं टेक्स्ट बॉक्स दृष्टिपथम् आयास्यति। निजविचारान् उटङ्कयतु, एंटर पिञ्जं च नुदतु। फेसबुक मध्ये भवान् निजमित्राणाम् अनुरोधाः क्रियाकलापाः च ज्ञातुं प्रभवति। प्रकटिता कृतयः तान् प्रकाशयन्ति। फेसबुक सम्प्रति कतिपय व्यापारान् यथा ग्राहकाणां सम्भाषणशैली, समवायानां संवर्धनविधानं च परिवर्तयति। तत्र तत्र प्रख्यात ब्राण्ड् इत्येतेषां प्रयोगः उपभोक्तॄणाम् आकर्षणाय सम्भावनानां साफल्येन कुरुते। व्यापारं संवर्धयितुं फेसबुक पृष्ठनिर्माणमपि फेसबुक इत्यस्य अन्यतम उपयोगेषु वर्तते। यतो हि संसाधनमेतत् निःशुल्कं वर्तते, भवान् सर्वतोदृशा अस्य साम्रथ्यस्य प्रयोगं स्वलाभाय कर्तुं प्रभवति। प्रोफाइल निर्माणं हेतु होम पेजेषु तलेत् स्थिते क्रिएट पेज क्लिक कुरु। लोकल बिजनेस और प्लेस इत्यस्मिन् नुदतु। ड्रॉप डाउन बॉक्स इत्यत्र सूचीबद्ध विकल्पेषु वर्गं चित्वा आवेदन विवरणं जातम्, यथा नगरं, संकेतः, संपर्क संख्यादयः पूरयतु। गेट स्टार्टेड इति पिञ्जं चिनोतु। आगामी विंडो फलके निज व्यापारस्य सर्वं अपि विवरण जातं भरणीयम्। भवान् यद् व्यापारं संवर्धयति तद्विषये आधारिक ज्ञानमपि तत्र उपपादयतु। निजपृष्ठे प्रोफाइल चित्रं योजयितुं भवान् सङ्गणके स्थितं चित्रं संश्लेष्टुं शक्नोति, अथवा निज वेब फलकतः आनेतुम् अपि प्रभवति। भवान् पृष्ठमेतत् निज प्रियतमं सूच्यां योजयितुमपि शक्नोति। भवान् स्वव्यापारे पेमेंट मोड इति संयोज्य अधिकेषु जनेषु एतस्य प्रापणं कर्तुं शक्नोति। यदि भवान् पेमेंट मोड योजयितुं नेच्छति तर्हि चरणमेतं त्यजतु। सम्प्रति भवतः व्यापारपृष्ठं विनिर्मितम्। यदि भवान् निज व्यापारपृष्ठे धनादान पद्धतिं योजयितुमिच्छसि चेत् तत् विंडो फलकमपि प्रकटयिष्यति। स्वदेशत्वेन भारतं चिनोतु। यदा भवान् कंटिन्यू पिञ्जं नुदति तदा एकं विंडो फलकं प्रकटितं भविष्यति, यच्च भवन्तं भवतः पत्र विषये पृच्छति। पत्र विवरणं प्रपूर्य सब्मिट इत्यत्र नुदतु। भविष्यत्काले क्रय विक्रयार्थं फेसबुक भवतः धनादान विवरणं सुरक्षितं करिष्यति। भवान् अकाउंट सेटिंग मध्ये कदापि विवरणजातं अपाकर्तुं योजयितुं वा शक्नोति। भवान् पृष्ठमेतत् सम्मर्शत्वेन मित्रेभ्यः सम्प्रेष्य तं लोकप्रियं विधातुमपि शक्नोति। निजपृष्ठं रोचकीकर्तुं भवान् मित्रेभ्यः बिल्ड ऑडियंस इति पिञ्जे नुदित्वा आमन्त्रणं प्रेषयितुमपि अर्हति। तत्र भवतः मित्राणां नामावली प्रकाशिता भविष्यति। भवान् स्वकीयं फेसबुक पृष्ठं विलोकयितुं चेतुं शक्नोति, आमन्त्रयितुमपि प्रभवति। भवान् पृष्ठे प्रदत्त विभिन्न चिह्नेषु नुदित्वा स्वपृष्ठस्य विवरणानि चित्राणि वा परिवर्तयितुं शक्नोति। स्टेटस मेसेज प्रेषयितुं स्टेटस बॉक्स मध्ये नुदतु। स्वसन्देशं टङ्कयतु, शेयर इत्यत्र नुदतु। कस्मिंचिदपि सन्देशे चित्रे वा निज प्रतिक्रियां प्रदातुं कमेंट इत्यत्र नुदतु। निज सूचकं टिप्पणीं पेटिकायां प्रापयितुं नुदतु। स्वटिप्पणीं टङ्कयतु, ततश्च एंटर पिञ्जं चिनोतु। फेसबुकतः साइन आउट कर्तुं गृहपृष्ठे उपरिष्टात् दक्षिणपार्श्वे ड्रॉप डाउन एरो इति पिञ्जे नोदनीयम्। फेसबुकतः बहिर्गन्तुं लॉग अधुना स्वयमेव फेसबुक प्रयोगं कर्तुं प्रयतताम्।
आम् सम्प्रति अहम् इयान्तु जानामि। प्रथम चरणः फेसबुक गृह पृष्ठे ईमेल आईडी फोन पासवर्ड इत्यत्र साइन इन इति नुडतु। द्वितीय चरणः अपडेट स्टेटस छायाचित्र संलग्न अपि एड फोटो वीडियो इत्यत्र नुदतु। तृतीय चरणः नुदनम विंडो समागमस्यति छायाचित्रम चयनीयः च ओपन इत्यत्र नुदतु। चतुर्थः चरणः संदेशं प्रेषयन्तु स्टेटस मेसेज इत्यस्य अदस्वात् ब्लैंक बॉक्स इत्यत्र नुदित्वा निज संदेशं टकयन्तु। पंचम चरणः ततः पोस्ट इति विकल्पं चित्वा प्रेषयन्तु। चलतु सम्प्रति ट्विटर माध्यमस्य प्रबल सामाजिक संचार विषये जानीमः। ट्विटर माध्यमेन भवान् आविश्वं व्याप्तुं शक्नोति। विश्वस्मिन्नपि विश्वे निज विचारान् प्रभावपूर्णरीत्या विनिमयितुं पारयति। एतच्च निःशुल्कमस्ति। सहैव भूरिजनैः मिथः सम्भाषणाय अस्योपयोगः क्रियते। ट्विटर माध्यमस्य प्रयोगाय अयं क्रमोऽनुपाल्यते। सर्वादौ ट्विटर माध्यमे संकेतं रचयतु www.twitter.com इत्यत्र गच्छतु। आवश्यक सूचना जातं सम्पूर्य साइन अप इति करोतु। एकवारं यदा भवान् स्वकीय संकेतं रचितवान् साफल्येन साइन इन इति अकरोत् तर्हि भवान् ट्विटर माध्यमस्य प्रयोगं कर्तुं शक्नोति। यदि भवान् निजानुयायिभिः सह कामपि सूचनां विनिमयितुमिच्छति तर्हि टेक्स्ट बॉक्स इत्यत्र निज सन्देशं लिखेत् तदनु अधोदत्त पिञ्जं नुदतु। ट्वीट सन्देशे केवलं 40-100 अक्षराणाम् एव प्रयोगः शक्यते, अतः सन्देशोऽयं संक्षिप्तः भवति। तेषां जनानाम् अनुसरणं कर्तुं येभ्यः भवान् ट्वीट सन्देशान् प्राप्तुम् ईहते गृहपृष्ठे प्रदत्त मेन्यू पिञ्जे नुदतु, ततश्च हु टू फॉलो इति स्थलात् अधो दर्शित फॉलो पिञ्जं नुदतु। कमपि जनं सूच्यां योजयितुं तस्य प्रोफाइल मध्ये गच्छतु, ततः उपकरणस्थले तस्य आइकन चिह्ने नोदनं करोतु, तदनु एड और रिमूव फ्रॉम लिस्ट इत्यनयोः चयनं करोतु। भवतः सूच्या साकम् एका मेन्यू सूची प्रकाशयिष्यते। भवान् नूतन सूची निर्माण विकल्पं चेतुं शक्नोति, उत वा उपस्थित सूच्यामेव जनान् योजयितुं शक्नोति। निज प्रोफाइल चित्रं निक्षेप्तुं भवान् निज प्रयोक्तुः अधोभागे ड्रॉप डाउन मेन्यू इत्यत्र सेटिंग इत्यस्मिन् नोदनं करोतु। ततः प्रोफाइल इति विकल्पं प्रणोद्य पुनः सङ्गणके तत् मञ्जूषां चेतुं यस्यां भवता चित्रं सुरक्षितमस्ति चूज फाइल इत्यत्र नुदतु। इदं चित्रं सर्वत्र फलके भवतः नाम्ना साकं प्रदर्शयिष्यते। इदं हि JPG, GIF अथवा PNG इत्यस्मिन् प्रारूपे भवतु, अथ च 100 KB मितात् न्यूनमात्रात्मकं स्यात्। प्रोफाइल इत्यस्य शेष विवरणं नाम स्थानं वेब फलकञ्चेति प्रपूरयितुं शक्नोति। यदि भवान् फेसबुक मध्ये ट्वीट सन्देशं प्रसारयितुमिच्छति चेत् प्रोफाइल तलस्य अधस्तात् पोस्ट्स योर ट्वीटर्स टू फेसबुक इति पिञ्जे नुदतु। ट्वीट माध्यमस्य प्राइवेसी व्यवस्थायाश्च समीक्षां करोतु। इदं हि भवतः सेटिंग व्यवस्थायाः अकाउंट अन्तर्गतं सूचीबद्धं भवति। एप्लीकेशन बॉक्स इति निरीक्ष्य अकाउंट सेव चेंज पिञ्जं नुदतु। समये समये गोप्य सुरक्षा संख्यां परिवर्तये च येन अकाउंट इत्यस्य सुरक्षा भवेत्। एतदर्थं सेटिंग विकल्पे पासवर्ड इत्यत्र नोदनीयम्। निज पुरातनं गोप्य सुरक्षा शब्दं निवेश्य वारद्वयं निज नूतन गोप्य सुरक्षा शब्दान् उटङ्कयतु। पुनः समापयितुं चेंज इति विकल्पे नोदनीयम्। निश्चप्रचं करोतु यत् भवान् ट्विटर माध्यमतः ईमेल पत्रं कदा प्राप्तुम् इच्छति। नोटिफिकेशन इति अन्तर्गतं कार्याणां सूची भवति। येषां कार्याणां कृते भवान् ईमेल पत्राणि प्राप्तुमिच्छति तदनु पेटिकाः निरीक्षणीयाः।
प्रत्येकं प्रोफाइल डिफॉल्ट पृष्ठभूमि वर्णिक योजनया साकं प्रारभते। अधो लिखित क्रमानुसारि भवान् अस्य निजीकरणं कर्तुम् अर्हति। सेटिंग इत्यस्य टैब मध्ये नोदनीयम्। भवान् चेंज बैकग्राउंड इमेज पिञ्जस्य प्रयोगेण उपलब्ध चित्रेषु पृष्ठभूमिं निर्मातुं शक्नोति। तदा निज सङ्गणकेन निक्षेपयितुं चूज फाइल इत्यत्र नुदतु। चेंज डिजाइन कलर्स इत्यत्र नुदतु, येन भवान् वर्णयोजनाभिः सममपि क्रीडितुं शक्नोति। पश्यामस्तावत् भवान् स्वसङ्गणकस्य उपयोगं कर्तुं शक्नोति न वा। ट्विटर गृहपृष्ठे ईमेल आईडी फोन यूजर नेम पासवर्ड इत्यत्र साइन इन इति नुदतु। इत्यत्र छायाचित्राणि संदेशः कंपोज न्यू ट्वीट इति टेक्स्ट बॉक्स इति लिखतु। नुदनम विंडो समागमस्यति। छायाचित्रं चयनीयः च ओपन इत्यत्र नुदतु। ट्वीट बटन इत्यत्र नुदतु। अधुना अहम् विश्वसिमि यत् भवान् फेसबुक ट्विटर चेति माध्यमद्वयस्य सारल्येन प्रयोगं कर्तुं प्रभवति। नूनमेव अग्रजे अहम् निश्चप्रचमेव कर्तुं प्रभवामि। चलतु एकस्मिन् क्रियाकलापे भागं भजामः। रोहन अपि भवान् जानाति यत् कानिचन वेब फलकानि एतादृशान्यपि सन्ति यानि भूरिविषयाणां विवरणम् उपपादयन्ति येषां प्रयोग भवान् कर्तुं शक्नोति। अग्रजे इमानि कानि वेब फलकानि सन्ति? एतानि सन्ति यूट्यूब विकिपीडिया चेति। एते द्वे फलके सर्वाधिक लोकप्रिय फलके वर्तेते, याभ्याः सूचनां प्राप्तुं विनिमयितुं च शक्यते। यूट्यूब गूगल समवायेन प्रस्तुतम् एकं निःशुल्कं वेब फलकमस्ति। इदं फलकं 75,000 वर्षे विनिर्मितं दृश्याङ्कन सञ्चार प्रेषणस्य मञ्चः अस्ति। यूट्यूब अर्बुद प्रायैः जनैः मूलरूपेण रचित दृश्याङ्कनानां गवेषणस्य दर्शनस्य विनिमयस्य च अनुमतिं प्रददाति। यूट्यूब विश्वस्मिन्नपि विश्वे जनैः साकं योजयितुं सूचनाः सम्प्रेषयितुं मञ्चम् उपपादयति, अथ च मूलसामग्रीसञ्चायकानां लघु बृहत् वा विज्ञापनदातॄणां कृते वितरणमञ्चत्वेन कार्यं करोति। यूट्यूब माध्यमं संचालयितुं भवान् अन्तर्जालीय संपृक्तताम् एडोब फ्लैश प्लेयर स्पीकर इति ध्वनि विस्तारक यंत्रं च अपेक्षते। प्रप्रथमं स्टार्ट पिञ्जं नुदतु, इंटरनेट एक्सप्लोरर इति नुदतु। यूट्यूब वेब पृष्ठं अवतरणं भविष्यति। पुनः एड्रेस बार इत्यत्र www.youtube.com इति उटङ्कयतु, ततः गो पिञ्जे नुदतु। भवान् पृष्ठस्य शीर्षस्थाने सर्च बार इति द्रष्टुं पारयति। अधुना सर्च आइटम अथवा सर्च कीवर्ड्स इति उटङ्कयतु, ततः सर्च पिञ्जं प्रणोद्य एंटर इति प्रणुदतु। पुनः सम्बद्ध दृश्याङ्कनम् अवलोकयितुं तस्य विवरणे प्रणुदतु। भवान् द्रक्ष्यति यतत्र प्रचित दृश्याङ्कनम् वीडियो प्लेयर मध्ये प्रचलिष्यति। भवान् वीडियो प्लेयर इत्यस्य अधस्तात् विभिन्नाः नियन्त्रकाः यथा प्ले पॉज वॉल्यूम म्यूट टोटल टाइम चेंज क्वालिटी फुल स्क्रीन चेति द्रष्टुं शक्नोति। भवान् वीडियो इति दृश्याङ्कनस्य अधस्तात् तस्य विवरणं टिप्पणीं च द्रष्टुं शक्नोति। गूगल सङ्केतस्य प्रयोगं कुर्वाणः भवान् यूट्यूब मध्ये साइन इन कर्तुं यूट्यूब वेब पृष्ठस्य दक्षिणकोणे सर्वोपरि साइन इन इति पिञ्जं नुदतु। तदा गूगल साइन इन पृष्ठं प्रकाशयिष्यति। अधुना भवान् निज ईमेल संकेतं गोप्य सुरक्षा शब्दं च उट्टङ्कयतु तथा साइन इन पिञ्जे नुदतु। यदि भवतः पार्श्वे गूगल संकेतः नास्ति चेत् भवान् तत् विरचयतु। यूट्यूब पृष्ठं प्रकटयिष्यति। अन्वेषणपेटिकायाः अनन्तरं अपलोड पिञ्जे नुदतु।
प्रथमवारम् उपयोगकर्तृभ्यः इदं निजीवाहिनीं स्थापयितुं निवेदयति, सहैव कतिपयव्यक्तिगतविवरणजातानि लिङ्गं जन्म तिथिश्चेत्यादीनि अपि पृच्छति। एतानि विवरणानि सम्पूर्य कण्टिन्यू टु अप्लोड् इति पिञ्जं नुदतु। पुनः सेलेक्ट् फाइल्स् टु अप्लोड् इति पिञ्जे नोदनं करोतु। अधुना सङ्गणकद्वारा यत् दृश्याङ्कनम् अप्लोड् कर्तुमिच्छति तत् ब्रौस् करोतु। पुनः ओपेन् इति पिञ्जं नुदतु। भवान् द्रक्ष्यति यत् दृश्याङ्कनस्य अप्लोडिङ्ग् इति अवतारणं समारब्धमस्ति, तदतोन्नतिश्च वेब् पृष्ठे भवता द्रक्ष्यते। यदा अवतरणं पूर्णतां याति तदा एकः सन्देशः अप्लोड् कम्प्लीट् इति प्रकटम् आयाति। भवान् तदनन्तरमपि दृश्याङ्कनं यूट्यूब् माध्यमे द्रष्टुं शक्ष्यति। पुनः ओपेन् पिञ्जं चित्वा तस्य शीर्षकं वर्णनं चापि योजयितुं शक्नोति, अथ च दृश्याङ्कनस्य गोपनीयता व्यवस्थामपि योजयितुं शक्नोति। यदा एकवारं दृश्याङ्कनस्य अवतारणानन्तरं भवान् वीडियो मैनेजर इत्यस्य प्रयोगं कृत्वा तस्य गोपनीयता व्यवस्थामपि परिवर्तितुं पारयति अथवा दृश्याङ्कनस्य अपाकरणमपि कर्तुं शक्नोति। प्रप्रथमं वीडियो मैनेजर इत्यस्मिन् पिञ्जं नुदतु। तदनु यद् दृश्याङ्कनम् अपाकरणीयमस्ति तस्मिन् नुदतु। तदा एक्शन्स् मेन्यू इत्यत्र नुदतु, अथ च डिलीट् विकल्पं चिनोतु। तदा एकः पुष्टीकरणसन्देशः आयास्यति, ततः येस् डिलीट् इति पिञ्जं नोदिते सति दृश्याङ्कनम् अपाकर्तं भविष्यति। सम्प्रति भवान् मह्यं दर्शयतु यत् यूट्यूब् माध्यमस्य प्रयोगं स्वयं कर्तुं शक्नोति न वा। अवश्यमेव। प्रथमः चरणः यूट्यूब् गृहपृष्ठे सैन् इन् इति नुदतु। द्वितीयः चरणः गूगल अकाउंट पेज इति आगमिष्यति। जीमेल पासवर्ड इत्यत्र नुदतु। तृतीयः चरणः अपलोड इति पिञ्जः नुदतु। चतुर्थः चरणः सेलेक्ट फाइल्स इत्यत्र नुदतु। पञ्चमः चरणः चलच्छायाङ्कनानि निष्कासनार्थम् ओपेन् बटन् इति नुदतु। षष्ठः चरणः निजलेखा पिहितं कुरु तदा सैन् औट् इति नुदतु। विकिपीडिया एकं वेब् एप्लिकेशन् तन्त्रं विद्यते यच्च जनेभ्यः वेब् फलके स्थापित विषयान् पठितुं सम्पादयितुम् अनुमतिं प्रददाति। कामपि सूचनां सञ्चारयितुं विकिपीडिया इत्यस्य प्रयोग कर्तुम् उपयोज्याः अनुक्रमाः इत्थं सन्ति। सर्वादौ विकिपीडिया फलके गच्छतु, तदा अन्वेषणे विषयं टङ्कयतु, भाषाचयनं करोतु, ततः एरो बटन् इति नुदतु। आगामिपृष्ठे भवता याचितानि विवरणानि प्रदर्शयिष्यते। पृष्ठस्य सर्वोपरि भागे पृष्ठस्य विषयाः तस्य प्रत्येकं भागस्य हैपर् लिङ्क् इत्यनेन समं भवन्ति। भवान् किमपि विशेषानुभागं प्रणोद्य तस्मिन् अनुभागे साक्षात् गन्तुं प्रभवति। सामान्यतः सर्वेषां पृष्ठानाम् अन्तिमं द्वितीयपृष्ठभागः सी आल्सो इति विकल्पस्य भवति, यत्र सम्बद्धलिङ्क् सम्पृक्तयः प्रदर्श्यन्ते अथ च रेफरेन्स् इति अन्तिमभागत्वेन भवति, यस्मिन् विषयाणां विविधाः सम्पृक्तयः प्रदीयन्ते। विकिपीडिया इत्यत्र कमपि लेखं सम्पादयितुम् एते क्रमाः अनुस्रियन्ते। प्रप्रथमं यदि भवान् वर्तमानसमये उपयोक्ता वर्तते चेत् सैन् इन् करोतु उत वा सङ्केतं रचयतु, ततः साफल्यपूर्वकं सैन् इन् इति कृत्वा पश्चात् एडिट् प्लस् इति सम्पृक्तौ नुदतु। अधुना तस्मिन् पृष्ठे लेखयुक्तमेकं विण्डो फलकम् उद्घटते, केषुचित् उट्टङ्कणं करोतु अथवा तत्र यल्लेखः उपलभ्यते तस्मिन् परिवर्तनं कुर्यात्।
यदि पृष्ठस्य शीर्षे भवान् एडिट इति विकल्पं न पश्यति चेत् संभवतः पूर्ण परिवर्तनस्य अधिक घटकानां करणैः पृष्ठमिदं सुरक्षितम् अस्ति। यदि भवान् लेखस्य भागे लघु परिवर्तनं करोति चेत् तस्य भागस्य पार्श्वे एडिट सम्पृक्तौ नुदतु। इदं विनैव पूर्ण लेखोद्घाटनं भवते लेखस्य तस्मिन् भागे परिवर्तितुम् अनुमतिं प्रदास्यति। सम्प्रति पृष्ठस्य अन्ते एडिट प्लस समरी बॉक्स मध्ये विहित परिवर्तनानां व्याख्यां प्रदद्यात्। स्वयं विहित परिवर्तनानां पूर्व समीक्षां कर्तुं शो प्रीव्यूड पिञ्जं नुदतु। यदि भवान् आत्मना कृत कार्यैः सन्तुष्टोऽस्ति चेत् पृष्ठस्य अधस्तात् सेव पेज पिञ्जं नुदतु। विकिपीडिया इत्यस्मिन् पृष्ठं निर्माणात् पूर्वं भवता कतिपय बिन्दवः ध्यातव्याः सन्ति। पृष्ठनिर्माणात् पूर्वं वार्तमानिकं लेखम् अन्विषतु। कतिपय लेख लेखनात् पूर्वं एतत् सुनिश्चेयं यतस्मिन् विषये पूर्वतः एव आंशिकरूपेण पूर्णरूपेण वा लेखाः उपलब्धाः तु न सन्ति। भवान् यद्विषये लिखन्नस्ति तस्य विषये सूचनानां स्रोतांसि गवेषणीयानि। आलेखस्रोतसां विषये विस्तृतनिर्देशाः विकिपीडियायाः WPCITE इति पृष्ठे उपलब्धाः सन्ति। विकिपीडिया एतेषु विषयेषु पृष्ठं निर्मातुम् अनुमतिं नैव ददाति। व्यापारार्थं निजोत्पादानां विज्ञापनं, वैयक्तिकनिबन्धाः, मूलानुसन्धानानि च पर्याप्तोद्धरणविहीनाः उल्लेखहीनाश्च विषयाः, प्रत्यक्ष परोक्षतया स्वसम्बद्धविषयाः, कस्मिंश्चित् व्यक्तौ सङ्घटने च आपत्तिकराविषयाः, स्थानीयलाभलेखविषयाः, प्रचलितवार्तानां विषयाः। विकिपीडिया इत्यस्य निजालेखे योगदानार्थम् उपायाः एवं सन्ति। प्रचारभाषां न योजयेत्। योजितसामग्र्याः उद्देश्यं नैसर्गिकमेव सुरक्षेत्। ग्राहकविषयात् निजसम्बन्धस्य प्रकटनम्। पृष्ठनिर्माणे व्यक्तिगतसङ्केतानां प्रयोगः न कुर्यात्। आवश्यकतानुकूलस्य प्रवेशे समानविषये कार्यं कर्तुं प्रायोजकाः गवेषणीयाः उत वा लेखविषये विचाराः प्रस्तवनीयाः। विकिपीडियायां पृष्ठनिर्माणस्य पदक्रमाः। प्रप्रथमं यदि भवान् वर्तमाने उपयोक्तास्ति चेत् साइन इन करोतु अथवा सङ्केतं रचयतु। सर्च बॉक्स इत्यत्र निजपृष्ठस्य शीर्षकम् उट्टङ्क्य गो इति नुदतु। यत् पृष्ठं भवता अनुरुद्धं तत् अस्तित्वे नास्ति चेत् सर्च पेज अन्विष्ट पृष्ठ विवरणे रक्तवर्णे आलेखस्य नामान्तरं यू मे क्रिएट द पेज इति सूचना प्रददाति। तदा भवान् रक्तालेखस्य नाम्नि नुदित्वा आलेखं लेखितुं शक्नोति। इदम् एकं ब्लैंक एडिटिंग विंडो उद्घाटयति। पृष्ठे शीर्षस्थाने प्रदत्तनिर्देशान् पठतु, ततः विषयलेखनं करोतु। अधुना पृष्ठस्य अन्ते एडिट समरी पेटिकायां स्वयमेव विहित परिवर्तनानां व्याख्यां ददातु। स्वयं कृतानां परिवर्तनानां शो प्रीव्यू पिञ्जे नोदनीयम्। शो चेंजेस इति पिञ्जः नुदतु। यदि भवान् स्वकृतकार्ये सन्तुष्टोऽस्ति चेत् पृष्ठस्य अधोभागे सेव पेज पिञ्जं मां दर्शयतु यत् किं भवान् विकिपीडिया माध्यमस्य प्रयोगं कर्तुं पारयति न वा। अस्तु, करोमि। प्रथमः विकिपीडिया गृहपृष्ठे भाषां चिनोत। द्वितीयः चरणः लॉगिन कृत्वा यूजरनेम पासवर्ड इति टङ्कयतु। तृतीयः चरणः सर्च बॉक्स इत्यत्र स्वविषयः निश्चेतव्यम्। चतुर्थः चरणः रक्तवर्णे भवतः विषये लिखतु। पञ्चमः चरणः शून्यपटले इयं समागमिष्यति। षष्ठः चरणः विषयं प्रकाशयतु।
सेव इति पृष्ठं रचयिष्यति। अहं निश्चप्रजं कथयितुं शक्नोमि यत् भवान् यूट्यूब विकिपीडिया विषये बहु किमपि ज्ञातवान्। चलतु एकस्मिन् क्रियाकलापे भागं भजामः। निजमित्रैः सम्बन्धिभिश्च साकं सम्पर्कयितुं कतिपये प्रविधयः सन्ति। अग्रजे व्हाट्सएप किमस्ति? व्हाट्सएप एकं विज्ञापनरहितं दूरभाषीयसन्देशतन्त्रं वर्तते, यच्च उपयोक्तॄणां लिखितसन्देशान्, दृश्याङ्कनसन्देशांश्च अन्तर्जालीय वाईफाई सौविध्येन डाटा सौविध्येन वा विनिमयितुम् अनुमतिं ददाति। उपयोगकर्तृभिः सन्देशशुल्कं नैव देयं भवति, परन्तु समवायः सेवाप्रदानार्थं वार्षिकं लघुशुल्कं स्वीकुरुते। व्हाट्सएप तन्त्रस्य दूरभाषे उपयोगार्थम् अधोदत्तपदक्रमान् अनुसरतु। सर्वादौ निज स्मार्टफोन इति सर्वसौविध्ययुते दूरभाषे मेन्यू इति विकल्पे गच्छतु। मेन्यू मध्ये प्ले स्टोर इति विकल्पं चिनोतु। भवान् दूरभाषीयामुखपटले यत्र एप्स, बुक्स, मूवीज, गेम्स चेत्यादि तन्त्रं, पुस्तकं, चलचित्रं, क्रीडाश्च समाविष्टाः सन्ति, तान् विनिर्दिश्य तत्तत् विषयाः अन्विष्यन्ताम्। सम्प्रति प्रदर्शितविकल्पेषु कमपि एकं विकल्पं नुदतु। अधुना अन्वेषणक्रमे व्हाट्सएप इति उट्टङ्कणं करोतु। तत्र एका सूची प्रकटिता भविष्यति, यत् सुष्ठु अस्ति, तत् अन्विष्य तत्र नुदतु। अधुना व्हाट्सएप तन्त्रं निजदूरभाषे स्थापयितुं इंस्टॉल इति पिञ्जं नुदतु। अधुना व्हाट्सएप उद्घाटयितुं तस्य चिह्ने नुदतु। सम्प्रति अत्र पुष्टीकरणम् उद्दिश्य भवतः दूरभाषसङ्ख्या अभियाचिष्यते। सङ्ख्यां विलिख्य ओके इति पिञ्जं नुदतु। सम्प्रति निजनाम अपि प्रवेशयतु। यदि इच्छति चेत् निज प्रोफाइल चित्रमपि संश्लेषयतु, ततः नेक्स्ट इति पिञ्जं नुदतु। व्हाट्सएप तन्त्रं स्वचालितरूपेण भवतः सम्पूर्ण सम्पर्कसूची आमन्त्रयिष्यते। सर्च बार इति अन्वेषणक्रमे सम्पर्कान् अन्विषतु येन भवान् सम्भाषितुम् ईहते, ततः तस्मिन् नुदतु। सम्प्रति एड्जेसेंट पटलं दृष्टिपथम् आयास्यति। भवान् तत्र पटलस्य तले प्रदत्तसन्देशपेटिकायां सन्देशं लेखितुं शक्नोति। अधोदत्ते वामकोणे पिञ्जान् प्रणोद्य इमोजी इत्यपि प्रवेशयितुं शक्यते। अधः वामकोणे प्रदत्तपिञ्जानां नोदनपूर्वकं वाचिकसन्देशमपि प्रेषयितुं शक्नोति। सम्प्रति दृश्याङ्कनं चित्रं वर्तमानस्थानं चेति सम्पर्कितेभ्यः प्रेषयितुम् ऑप्शन अकॉर्डिंग टू योर प्रेफरेंस इति उपरितन दक्षिणपिञ्जं प्रणोद्य निजाभिरुच्यनुसारि चिनोतु। सम्प्रति आवेदनस्य अन्य सौविध्यम् उपयोक्तुं निज सर्वसौविध्यान्वित दूरभाषस्य वामे दक्षिणे वा पिञ्जेषु नोदनं करोतु। तदा प्रदत्तपटलं दृग्गोचरी भविष्यति। यदि भवान् केनापि साकं सम्भाषितुम् ईहते, तर्हि न्यू चैट इति विकल्पं चिनोतु। एकस्मिन्नेव स्थाने भूरि जनैः समं सम्भाषितुं समूहनिर्माणाय न्यू ग्रुप पिञ्जं नुदतु। तदेव सन्देशं एकाधिकप्राप्तकर्तृषु प्रेषयितुं न्यू ब्रॉडकास्ट लिस्ट इत्यत्र नुदतु। सम्पर्कसूच्यां गन्तुं कॉन्टैक्ट पिञ्जं नुदतु। निजवक्तव्यम् अवतारयितुं पिञ्जं नुदतु। तत्र आसन्नपटलं दृष्टिपथम् आयास्यति। स्वपक्षतः चितः विवरणः स्वस्थितिः अन्वीक्षयेत्। यदि भवान् सेटिंग व्यवस्थां परिवर्तितुम् इच्छति चेत्
सेटिंग पिञ्जं नुदतु तत्सम्बद्ध पटलम् उद्घटिष्यते। अधिकविवरणम् अधिगन्तुम् हेल्प् इति पिञ्जं नुदतु। निजनाम प्रोफाइल चित्रं च परिवर्तितुं प्रोफाइल पिञ्जं नुदतु। वैयक्तिक व्यवस्थां परिवर्तितुं शुल्कं प्रदातुं संख्यां परिवर्तितुं संकेतं अपाकर्तुं संजालं उपयोक्तुं च अकाउंट पिञ्जे नुदतु। स्वकीय संभाषण सूचनां संपर्क व्यवस्थां च बोद्धुं चैट सेटिंग्स नोटिफिक माम दर्शयतु भवान व्हाट्सएप तंत्रस्य प्रयोगं कर्तुं प्रभवति न वा। नूनमेव प्रथमः चरणः स्वचलदूरभाषायन्त्रे व्हाट्सएप इति संकेतः नुदतु। द्वितीयः चरणः येन समं संभाषयितुम् इच्छसि तत्र तस्य नाम इति लिखतु। तृतीयः चरणः सन्देशः लिखतु सेंड इत्यत्र नुदतु। चतुर्थः चरणः वीडियो फोटो प्रेषयतु। गैलरी इति समागमिष्यति वीडियो फोटो नुदतु। रोहन त्वया विलोकितं यत् अन्तर्जालीय सामाजिक संजाल सेवानां संचाराय प्रयोगः कियान् सरलः वर्तते। यद्यपि एतेषां फलकानां दुरुपयोगेण कतिपय वैधानिक समस्याश्चापि समायान्ति। एवं वा, कीदृश्यो वैधानिक्यः समस्याः? सामाजिक संचारस्य वैधानिक प्रकरणानि ताभिः अन्तर्जालीय कार्याणां त्रुटिभिः सम्बद्धानि सन्ति यैः नागरिक आपराधिक कृत्यानि जायन्ते। सामाजिक संचार माध्यमानि भारतस्य सूचना प्रौद्योगिकी अधिनियमस्य 2000 वर्षस्य अर्थे मध्यस्थानि सन्ति। सामाजिक संचार संजाल फलकानि तत्तत् विभिन्न त्रुटीनां कृते उत्तरदायित्वपूर्णानि वर्तन्ते यानि च विध्यानुसारि दण्डनीयानि सन्ति। उदाहरणार्थं भारते सामाजिक संचार संजाल फलकानि IPRS इत्यनेन सममेव अन्तर्जालीय कॉपीराइट्स इति स्वामित्वाधिकारस्य उल्लंघनार्थमपि उत्तरदायी वर्तते। केचन अवैधानिकाः गतिविधयः ये च सामाजिक संचार माध्यमैः संपृक्ताः भवितुं शक्नुवन्ति ते इत्थं सन्ति। अभिव्यक्तेः स्वतंत्रता अन्वेषणस्य निग्रहणस्य च प्रकरणानि स्वामित्वाधिकरणस्य उल्लंघनस्य अन्य बौद्धिक अधिकार विषयाः व्यक्तिगत प्रचारस्य गोपनीयतायाश्च उल्लंघनम् अश्लीलापमानजनक सामग्रीणां प्रेषण भारतीय संविधाने कतिपये नियमाः विनियमाश्च वर्तन्ते ये IT नियमस्य धारा 66 इति आच्छादयन्ति। एतेषां नियमानाम् उल्लंघने दण्डविधानम् इत्थमस्ति। कश्चिदपि जनः यः सङ्गणकद्वारा उत वा अन्य संचारयन्त्रेण कदाचित् तर्जनापूर्णाम् आक्रामकशैलीयुतां च सूचनां प्रेषयति। कतिपय मृषा सूचनाः याश्च समाजे जनेषु वा सङ्कटं बाधां वा जनयन्ति देशे घृणा द्वेषता शत्रुता संवर्धयन्ति ताः अपि दण्डनीयाः भवन्ति। वैद्युत आण्विक प्रपत्राणि यैः पत्र प्रापकाः वञ्च्यन्ते परिपीड्यन्ते छल्यन्ते च तेषां मूल प्रेषकाय अपि एकवर्षात्मक कारावासतः 3-वर्षात्मक कारावासस्य दण्डः प्रकल्प्यते अथवा आर्थिक दण्डस्यापि प्रावधानं वर्तते। अग्रजे अहं न जानामि स्म यत् सर्वसौविध्ययुत दूरभाष टैबलेट यन्त्रादिषु इयन्तः लाभप्रदाः उपयोगिनश्च उपक्रमाः भवन्ति। इदं तु अतीव रोमाञ्चकरं वर्तते।
इदमेव अस्ति रोहन, अधुनावधि भवान् सन्देशसेवानां विषये शिक्षितवान्। सम्प्रति वयम् आनन्ददायके क्रियाकलापे भागं भजावः।